पञ्चाशः सर्गः प्रहस्तप्रश्नः। तमुद्वीक्ष्य महाबाहुः पिङ्गाक्षम् पुरतस्थितम् रोषेण महताविष्टो रावणो लोकरावणः। शङ्काहतात्मा दध्यौ स कपीन्द्रम् तेजसावृतम् किमेष भगवान्नन्दी भवेत् साक्षादिहागतः। येन शप्तोऽस्मि कैलासे मया सञ्चालिते पुरा सोऽयं वानरमूर्तिः स्यात् किंचिद्बाणोऽपि वासुरः। स राजा रोषतां राक्षः प्रहस्तं मन्त्रिसत्तमम् कालयुक्तमुवाचेदं वचो विपुलमर्थवत्। दुरात्मा पृच्छ्यतामेष कुतः किं वास्य कारणम् वनभङ्गे च कोऽस्यार्थो राक्षसीनां च तर्जने। मत्पुरीमप्रधृष्यां वाक् अमने किं प्रयोजनम् आयोधने वा किं कार्यम् पृच्छ्यतामेष दुर्मतिः। रावणस्य वचः श्रुत्वा प्रहस्तो वाक्यमब्रवीत् समाश्वसिः भद्रं ते न भीक्कार्यात् त्वया कपे। यदि तावत्त्वमिन्द्रेण प्रेषितो रावणालयम् तत्त्वमाख्याहि मा भूत्ते भयं वानरमोक्ष्यसे। यदि वैश्रवणस्य त्वं यमस्य वरुणस्य वा चारुरूपमिदं कृत्वा प्रविष्टो न पुरीमिमां विष्णुना प्रेषितो वापि दूतो विजयकाङ्क्षिणा न हि ते वानरं तेजो रूपमात्रं तु वानरं तत्त्वतः कथयस्वाद्य ततो वानरमोक्ष्यसे। अनृतं वदतश्चापि दुर्लभं तव जीवितम् अथवा यन्निमित्तं ते प्रवेशो रावणालये। एवमुक्तो हरिवरः तदा रक्षो गणेश्वरम् अब्रवीन्नास्मि शक्रस्य यमस्य वरुणस्य वा धनदेन न मे सख्यं विष्णुना नास्मि चोदितः। जातिरेव मम त्वेषा वानरोऽहमिहागतः दर्शने राक्षसेन्द्रस्य दुर्लभे तदिदं मया। वनं राक्षसराजस्य दर्शनार्थे विनाशितम् ततस्ते राक्षसाः प्राप्ता बलिनो युद्धकाङ्क्षिणः। रक्षणार्थं तु देहस्य प्रतियुद्धामया रणे अस्त्रपाशैर्न शक्योऽहं बन्धुं देवासुरैरपि। पिता महादेववरो ममाप्येषोऽभ्युपागतः राजानं द्रष्टुकामेन मयास्त्रमनुवर्तितं। विमुक्तो ह्यहमस्त्रेण राक्षसैस्त्वभिपीडितः केनचिद् राजकार्येण सम्प्राप्तोऽस्मि तवान्तिकम्। दूतोऽहमिति विज्ञेयो राघवस्यामि तौजसः श्रूयतां चापि वचनं मम पथ्यमिदं प्रभो। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे प्रहस्तप्रश्नो नाम 50 सर्गः।